Namaste devotees. Let's listen to a very powerful Rudrastuti mantra in this video. This mantra is taken from Sri Kurma Purana. The devotee who will listen to this powerful mantra for 108 times will get freedom from all types of fear, including Mrityubhaya. Sakala Aishwarya will be obtained, that is, all types of wealth will be obtained, and Daridrata, that is, poverty will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Mahadevaya Namaha. त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम्
त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम्
उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम्
त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम्
उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम् त्रिलोचनं लेलिहानमादित्यं परमेष्टिनम् उग्रं पशुपतिं भीमं भास्करं तमसः परम्